गणेशाय नमः हस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरु बीजम् दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगः नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्नः कस्य तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृण्ष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते ये त्वां स्मरन्ति देवेशी रक्षसीता न संशयः प्रेतसंस्थातु चामुण्डावाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै नमस्ते स्तु महारौद्रीमहाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षी शत्रूणां भयवर्धिनी प्राख्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षे कुदीच्यां रक्षकौबीरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदथस्तात् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डाशववाहना जया मे अग्रतस्थातु विजयास्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखा मे द्योतिनी रक्षेदु मामूर्ध्नि व्यवस्थिता मालाधरी ललाटे ला च भ्रुवौ रक्षेद्यश्वसिनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषुर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौकालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्टी च चर्चिका अधरी जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षे द्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठी नलिकां नलकूबरी स्कन्धयो खड्गिनी रक्षेत् बाहुमे भज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा नखाचूलीश्वरी रक्षे कुक्षौ रक्षेन्नरी स्तनौ रक्षेन्महालक्ष्मीर्मोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी गुह्यं गुह्येश्वरी तथा पूतना कामिकामे गुदे महिषवाहिनी भगवती रक्षे जानुनी विंध्यवासिनी जङ्घी महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंहि च चा पादो चामित तेजसी पादाङ्गुलीः श्रीर्मे रक्षी पादा नखान्दंष्ट्राकराली च केषांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जाव मां सान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकेशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानं समानुदानमेव च वज्रहस्ता च मेरेक्षे प्राणं कल्याणशोभना रसिरूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षे नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेच्छुभम् आत्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्व पराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामतिदुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला तस्य त्रैलोकेष्व पराजितः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लोता विस्फोटकादयः स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले चराश्चैव जलजाश्चोपदेशिकाः सहजाकुलजामाला शाकिनी डाकिनी तथा अन्तरिक्ष च राघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्ष गन्धर्व कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञ परम् यशसा सोपि सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते श्रीगणेशाय नमः अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्या सोक्तमातरुबीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे जपि विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्नः कस्य तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृण्णुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसीता न संशयः प्रेतसंस्थातु चाण्डा वाराही महिषासना ऐन्द्रीगज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारीशिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ती रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षी शत्रूणां भयवर्धिनी प्राख्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेव तु वाराही खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदीच्यां रक्षकीरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्तात् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डाशववाहना जयामि अग्रतस्थातु विजयास्थातु स्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामि द्योतिनी रक्षेतु मा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यश्वसिनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषुर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षे कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्टी च चर्चिका चामृतकला चामृतकलाजिह्वायां च चा सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षे द्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशी धनुर्धरी नीलग्रीवालिकां नलकोबरी स्कन्धयो खड्गिनी रक्षेत् बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा नखाचूलेश्वरी रक्षे कुक्षौ रक्षेन् नलेश्वरी स्तनौ रक्षेन् महालक्ष्मीर्मोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्घी महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंहि च चा पादौ चामित तेजसी पादाङ्गुलीः श्रीर्मे रक्षीत्पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केषांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जाव मांसान्यस्थिमेदांसि पार्वती कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकेशे चूडामणिस्तथा ज्वालामुखी नख ज्वाला अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानु तथा व्यानं समानुदानमेव च वज्रहस्ता च मेरेक्षे प्राणं कल्याणशोभना प्रसिरूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षे नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर् विजया सर्वतस्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदि शुभम् आत्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्व पराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामतिदुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत्तस्य त्रैलोकेष्व पराजितः जीवे द्वशतं नश्यन्ति व्याधयः सर्वे विस्फोटकादयः स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखे चराश्चैव जलजाश्चोपदेशिकाः सहजाकुलजामाला शाकिनी दाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्ष गन्धर्व राक्षसा ब्रह्म कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञ परम् यशसा वर्धति सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति श्रीवाराहपुराणे हरिहरब्रह्मविरचितं देव्या कवचं सम्पूर्णम्